ओम श्री गुरुभ्यो नमः हरिः ओम। षट्पालाशाः सोमपीठस्यावरुध्यै एकविंशतिः सम्पद्यन्ते एकविंशतिर्वै देवलोकाः द्वादशमासाः पञ्चर्तवः त्रयैमे लोकाः असावादित्य एकविंशः एष सुवर्गो लोकः सुवर्गस्य लोकस्य समष्ट्यै शतं पशवो भवन्ति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति सर्वं वा अश्वमेध्याप्नोति अपरिमिता भवन्ति अपरिमितस्यावरुध्यै ब्रह्मवादिनो वदन्ति कस्मात् सत्यात् दक्षिणतो अन्येषां पशूनामवद्यन्ति उत्तरतोऽश्वस्येति वारुणो वा अश्वः एषा वै वरुणस्य दिक् स्वायामेवास्य दिश्यवद्यति यदितरेषां पशूनामवद्यति शतदेवत्यन्तेनावरुन्धे चिते एग्नावधिवैतसे कटेष्वञ्चिनोति अप्सु यो निर्वा अश्वः अप्सुजो वेतसः स्व एवैनं योनौ प्रतिष्ठापयति पुरस्तात् प्रत्यञ्चन्तु परञ्चिनोति पश्चात् प्राचीनङ्गो मृगम् प्राणापानावेवास्मिन् संयञ्चौ दधाति अश्वन्तो परङ्गो मृगमिति सर्वहुत एतान् जुहोति येषां लोकानाम् अभिजित्यै आत्मनाभिजुहोति सात्मानमेवैनं सतनुं करोति सात्मामुष्मिल्लोके भवति य एवं वेद अथो वसोरेव धारान्तेनावरुन्धे
इलुवर्धाय स्वाहा बलिवर्धाय स्वाहेत्याह इलुवर्धाय स्वाहा बलिवर्धाय स्वाहेत्याह इलुवर्धाय स्वाहा बलिवर्धाय स्वाहेत्याह संवत्सरो वा इलुवर्धः संवत्सरो वा इलुवर्धः संवत्सरो वा इलुवर्धः परिवत्सरो बलिवर्धः परिवत्सरो बलिवर्धः परिवत्सरो बलिवर्धः संवत्सरादेव परिवत्सरादायुरवरुन्धे देव परिवत्सरादायुरवरुन्धे संवत्सरादेव परिवत्सराय सरादायुरवरुन्धे Once more. संवत्सरादेव परिवत्सरादायुरवरुन्धे आयुरेवास्मिन् दधाति आयुरेवास्मिन् दधाति तस्मादश्वमेधयाजी जरसा विस्रसामुल्लोकमेति तस्मादश्वमेधयाजी जरसा विस्रसावल्लोकमेति तेजसो वरुध्यै भवन्त्यश्वो गोमृगमिलुवर्तश्चत्वारि च एकविंशो अग्निर्भवति एकविंशस्तोमः एकविंशतिर्यूपा आह यथा वा अश्वा वर्षभा वा वृषाणः सग्गस्फुरेरन् एवमेतत्स्तोमाः सग्गस्फुरन्ते यदेकविंशाः ते यत्समृच्छेरन् अन्येता आस्य यज्ञः द्वादश एवाग्निः स्यादित्याहुः द्वादशस्तोमः एकादशयूपा आह यद्वादशो अग्निर्भवति द्वादशमासा संवत्सरः संवत्सरेणैवास्मा अन्नमवरुन्धे यद्दशयूपा भवन्ति दश अक्षरा विराट् अन्नं विराट् विराजैवान्नाद्यमवरुन्धे य एकादशः स्तन एवास्यैषः दुह एवैनान्तेन तदाहुः यद्वादशो अग्निः स्याद्वादशस्तोम एकादशयूपा आह यथा स्थूरिणायायात् तादृक्तत् एकविंश एवाग्निः स्यादित्याहुः एकविंशस्तोमः एकविंशतिर्यूपा आह यथा प्रष्टिभिर्याति
तादृगेव तत् तादृगेव तत् यो वा अश्वमेधे तिस्रः ककुभो वेद यो वा अश्वमेधे तिस्रः ककुभो वेद यो वा अश्वमेधे तिस्रः ककुभो वेद ककुद्धराज्ञां भवति ककुद्धराज्ञां भवति ककुद्धराज्ञां भवति एकविगंशो अग्निर्भवति एकविंशो अग्निर्भवति एकविंशो अग्निर्भवति एकविगंशस्तोमः एकविंशस्तोमः एकविंशस्तोमः एकविंशतिर्यूपाः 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 एतावा अश्वमेधे तिस्रः ककुभः एतावा अश्वमेधे तिस्रः ककुभः एतावा अश्वमेधे तिस्रः ककुभः य एवं वेद एवं वेद ककुद्धराज्ञां भवति ककुद्धराज्ञां भवति ककुद्धराज्ञां भवति यो वा अश्वमेधे त्रीणि शीर्षाणि वेद यो वा अश्वमेधे त्रीणि शीर्षाणि वेद यो वा अश्वमेधे त्रीणि शीर्षाणि वेद शिरोहराज्ञां भवति शिरोहराज्ञां भवति शिरोहराज्ञां भवति एकविंशो अग्निर्भवति एकविंशो अग्निर्भवति एकविंशो अग्निर्भवति एकविंशस्तोमः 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 एकविंशतिर्यूपाः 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 एतानि वा अश्वमेधे त्रीणि शीर्षाणि एतानि वा अश्वमेधे त्रीणि शीर्षाणि एतानि वा अश्वमेधे त्रीणि शीर्षाणि य एवं वेद एवं वेद एवं वेद शिरोहराज्ञां भवति शिरोहराज्ञां भवति शिरोहराज्ञां भवति द्वादशस्तोमः स एव तच्छिरोहराज्ञां भवति षट्च द्वादशस्तोमस्य एव तच्छिरोहराज्ञां भवति षट्च द्वादशस्तोमस्य एव तच्छिरोहराज्ञां भवति षट्च देवा वा अश्वमेधे पवमाने देवा वा अश्वमेधे पवमाने देवा वा अश्वमेधे पवमाने स्वर्गं लोकन्न प्राजानन् स्वर्गल्लोकन्न प्राजानन् स्वर्गल्लोकन्न प्राजानन् तमश्वः प्राजानात् तमश्वप्राजानात् यदश्वमेधेष्वेन मेध्येनोदञ्चो बहिष्पवमानगं सर्पन्ति यदश्वमेधेष्वेन मेध्येनोदञ्चो बहिष्पवमानगं सर्पन्ति यदश्वमेधेष्वेन मेध्येनोदञ्चो बहिष्पवमानगं सर्पन्ति स्वर्गस्य लोकस्य प्रज्ञा आत्यै स्वर्गस्य लोकस्य प्रज्ञा आति स्वर्गस्य लोकस्य प्रज्ञा आति न वै मनुष्यः सुवर्गं लोकमञ्जसा वेद वैव नश्यस्व वर्गं लोकमञ्जसा वेद न वैव नश्यस्व वर्गं लोकमञ्जसा वेद अश्वो वै सुवर्गं लोकमञ्जसा वेद अश्वो वै सुवर्गं लोकमञ्जसा वेद अश्वो वै सुवर्गं लोकमञ्जसा वेद यदुद्गातोद्गायेत् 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 यथा क्षेत्रज्ञोऽन्येन पथा प्रतिपादयेत् यथाक्षे एतज्ञोन्येन वधा प्रतिपादयेत् यथाक्षे एतज्ञोन्येन वधा प्रतिपादयेत् तादृक्तत् तादृक्तत् उद्गातारमपरुध्य उद्गातारमपरुध्य अश्वमुद्गीताय वृणीते अश्वमुद्गीताय वृणीते यथा क्षेत्रज्ञोऽञ्जसा नयति यथा क्षेत्रज्ञोञ्च सारयति यथा क्षेत्रज्ञोञ्च सारयति एवमेवैनमश्वः सुवर्गं लोकमञ्जसा नयति एवमेवैनमश्वस्वर्गं लोकमञ्जसा नयति एवमेवैनमश्वस्वर्गं लोकमञ्जसा नयति पुच्छमन्वारभन्ते मुख्यमन्वारभन्ते स्वर्गस्य लोकस्य समष्ट्यै स्वर्गस्य लोकस्य समष्ट्यै किं करोति किं करोति
सामैवाकः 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 हिंकरोति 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 उद्गीत एवास्य सः उद्गीत एवास्य सः उद्गीत एवास्य सः वडवा उपरुन्धन्ति वडवा उपरुन्धन्ति वडवा उपरुन्धन्ति मिथुनत्वाय प्रजात्यै मिथुनत्वाय प्रजात्यै मिथुनत्वाय प्रजात्यै अथो यथोपगातार उपगायन्ति यथोपगातारमुपगायन्ति यथोपगातारमुपगायन्ति तादृगेव तत् तादृगेव तत् तादृगेव तत् उदगासीदश्वो मेध्य इत्याह प्राजापत्यो वा अश्वः प्रजापतिरुद्गीतः उद्गीतमेवावरुन्धे अथो ऋक्सामयोरेव प्रतितिष्ठति हिरण्येनोपाकरोति ज्योतिर्वै हिरण्यम् ज्योतिरेव मुखतो दधाति यजमाने च प्रजासु च अथो हिरण्यज्योतिरेव यजमानः सुवर्गं लोकमेति तत्स उपाकरोति चत्वारि च पुरुषो वै यज्ञः यज्ञः प्रजापतिः यदश्वे पशून् नियुञ्जन्ति यज्ञादेव तद्यज्ञं प्रयुङ्क्ते अश्वन्तु परङ्गो मृगम् तानग्निष्ठ आलभते सेनामुखमेव तत्सर्गस्यति तस्माद्राजमुखं भीष्मं भावुकम् आग्नेयं कृष्णग्रीवं पुरस्ताल्ललाटे पूर्वाग्निमेव तं कुरुते तस्मात् पूर्वाग्निं पुरस्तात् स्थापयन्ति पौष्णमन्वञ्चम् अन्नौ वै पूषा तस्मात् पूर्वाग्नावाहार्यमाहरन्ति ऐन्द्रापौष्णमुपरिष्टात् ऐन्द्रो वैराजन्योन्नं पूषा अन्नाद्येनैवैनमुभयतः परिगृह्णाति तस्माद्राजन्यो अन्नादो भावुकः
आग्नेयौ कृष्णग्रीवौ बाहुवोः बाहुवोरेव वीर्यं धत्ते तस्माद्राजन्यो बाहुबली भावुकः त्वाष्ट्रौ लोमशसक्थौ सख्योः सख्योरेव वीर्यं धत्ते तस्माद्राजन्य ऊरुबली भावुकः क्षितिपृष्ठौ बार्हस्पत्यौ पृष्ठे ब्रह्मवर्चसमेवो वरिष्ठाद्धत्ते अथो कवचे एवैते अभितः पर्यूहते तस्माद्राजन्यः सन्नद्धो वीर्यं करोति धात्रे पृषोधरमधस्तात् प्रतिष्ठामेवैतां कुरुते अथो इयं वै धाता अस्यामेव प्रतिष्ठति शौर्यं बलक्षं पुच्छे उत्सेदमेव तं कुरुते तस्मादुत्सेदं भये प्रजा अभिसर्गस्य श्रयन्ति कुरुते धत्ते कुरुते पञ्च च सांग्रहण्या चतुष्टयो यो वै यः पितुश्चत्वारो यथा निक्तं प्रजापतये त्वा यथा प्रोक्षितं विभूराः प्रजापतिरकामयताश्वमेधेन प्रजापतिर्न किञ्चन सावित्रमा ब्रह्मन् प्रजापतिर्देवेभ्यः प्रजापतिरक्षागंसि प्रजापतिरक्षागंसि किंचन सावित्र once more प्रजापतिमीप्सति विभोराश्वनामान्यं भागस्येकयूपो राज्युतालमेकविगंशो देवाः पुरुषस्त्रयो विगंशतिः
साङ्ग्रहण्या तस्मादश्वमेधया जीयत्परिमिता यद्यज्ञमुखे यो दीक्षां देवानेव त्रयैमे सिताय प्राणापानावेवास्मिन् तस्माद्राजन्य एकनवतिः साङ्ग्रहण्या सर्गश्रयन्ती प्रजापतिरश्वमेधमसृजत हरिः ॐ।